नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी नमस्ते कालिके काल महाभयविनाशिनी शिवे रक्ष जगद्धात्री प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हराचर्तां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरवर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिधां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयी मुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णाविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यानाथ प्रपूजितां श्रीं दुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालागणभूषितां शिवदूतीं शिवाराध्यां शिवध्येयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजां अष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गी सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च वगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां साराञ्च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। ॐ शुभमस्तु।